अथाङ्गपूजा। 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 चिन्तित भक्त इष्ट दायकाय नमः। गुरु पादुके पूजयामि। चिन्तित भक्त इष्ट दायकाय नमः। गुरो पादुके पूजयामि। चिन्तित भक्त इष्ट दायकाय नमः। गुरु पादुके पूजयामि। चिन्तित भक्तेष्टदायकाय नमः। गुरुपादुके पूजयामि। चिन्तितभक्तेष्टदायकाय नमः। गुरुपादुके पूजयामि। चिन्तितभक्तेष्टदायकाय नमः। गुरुपादुके पूजयामि। घोर अधिक अघ ओघ निवारकाय नमः। पादतले पूजयामि। घोर अधिक अघ ओघ निवारकाय नमः। पादतले पूजयामि। घोर अधिक अघ ओघ निवारकाय नमः। पादतले पूजयामि। घोराधिकाघौघ निवारकाय नमः। पादतले पूजयामि। घोराधिकाघोघनिवारकाय नमः। पादतले पूजयामि। घोराधिकाघोघनिवारकाय नमः। पादतले पूजयामि। अव्याज करुणा मूर्तये नमः। पादाङ्गुलीः पूजयामि। अव्याज करुणा मूर्तये नमः। पादाङ्गुलीः पूजयामि। अव्याज करुणा मूर्तये नमः। पादाङ्गुलीः पूजयामि। अव्याजकरुणामूर्तये नमः। पादाङ्गुलीः पूजयामि। अव्याजकरुणामूर्तये नमः। पादाङ्गुलीः पूजयामि। अव्याजकरुणामूर्तये नमः। पादाङ्गुलीः पूजयामि। श्रुति सीमन्त सिन्दूरी कृत पाद अब्ज धूलिकाय नमः। पादौ पूजयामि। श्रुति सीमन्त सिन्दूरी कृत पाद अब्ज धूलिकाय नमः। पादौ पूजयामि। श्रुति सीमन्त सिन्दूरी कृत पाद अब्ज धूलिकाय नमः। पादौ पूजयामि। श्रुतिसीमन्तसिन्दूरीकृत पादाब्जधूलिकाय नमः। पादौ पूजयामि। श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिकाय नमः। पादौ पूजयामि। श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिकाय नमः। पादौ पूजयामि। ब्रह्म आत्म ऐक्य स्वरूपिणे नमः। जङ्घे पूजयामि। ब्रह्मा आत्मा ऐक्य स्वरूपिणे नमः। जङ्घे पूजयामि। ब्रह्मा आत्मा ऐक्य स्वरूपिणे नमः। जङ्घे पूजयामि। ब्रह्मात्मैक्यस्वरूपिणे नमः। जङ्घे पूजयामि। ब्रह्मात्मैक्यस्वरूपिणे नमः। जङ्घे पूजयामि। ब्रह्मात्मैक्यस्वरूपिणे नमः। जङ्घे पूजयामि। भाव अभाव विवर्जिताय नमः। जानुनी पूजयामि। भाव अभाव विवर्जिताय नमः। जानुनी पूजयामि। भाव अभाव विवर्जिताय नमः। जानुनी पूजयामि। भावाभावविवर्जिताय नमः। जानुनी पूजयामि। भावाभावविवर्जिताय नमः जानुनी पूजयामि। भावाभावविवर्जिताय नमः जानुनी पूजयामि। आबाल गोप विदिताय नमः ऊरू पूजयामि। आबाल गोप विदिताय नमः ऊरू पूजयामि। आबाल गोप विदिताय नमः ऊरू पूजयामि। आबालगोपविदिताय नमः ऊरू पूजयामि। आबालगोपविदिताय नमः ऊरू पूजयामि। आबालगोपविदिताय नमः ऊरू पूजयामि। तत्पद लक्ष्य अर्थाय नमः कटिं पूजयामि। तत्पद लक्ष्य अर्थाय नमः कटिं पूजयामि। तत्पद लक्ष्य अर्थाय नमः कटिं पूजयामि। तत्पदलक्ष्यार्थाय नमः कटिं पूजयामि। तत्पदलक्ष्यार्थाय नमः कटिं पूजयामि। तत्पदलक्ष्यार्थाय नमः कटिं पूजयामि। आ ब्रह्म कीट सृष्टि कर्त्रे नमः नाभिं पूजयामि। आ ब्रह्म कीट सृष्टि कर्त्रे नमः नाभिं पूजयामि। आ ब्रह्म कीट सृष्टि कर्त्रे नमः नाभिं पूजयामि। आ ब्रह्मकीटसृष्टिकर्त्रे नमः नाभिं पूजयामि। आ ब्रह्मकीटसृष्टिकर्त्रे नमः नाभिं पूजयामि। आ ब्रह्मकीटसृष्टिकर्त्रे नमः नाभिं पूजयामि। सकल आगम सन्दोह शुक्ति सम्पुट मौक्तिकाय नमः उदरं पूजयामि। सकल आगम सन्दोह शुक्ति सम्पुट मौक्तिकाय नमः उदरं पूजयामि। सकल आगम सन्दोह शुक्ति सम्पुट मौक्तिकाय नमः उदरं पूजयामि। सकलागमसन्दोह शुक्तिसम्पुटमौक्तिकाय नमः उदरं पूजयामि। सकलागमसन्दोहशुक्तिसम्पुटमौक्तिकाय नमः उदरं पूजयामि। सकलागमसन्दोहशुक्तिसम्पुटमौक्तिकाय नमः उदरं पूजयामि। आश्रित वत्सलाय नमः हृदयं पूजयामि। आश्रित वत्सलाय नमः हृदयं पूजयामि। आश्रित वत्सलाय नमः हृदयं पूजयामि। आश्रितवत्सलाय नमः हृदयं पूजयामि। आश्रितवत्सलाय नमः हृदयं पूजयामि। आश्रितवत्सलाय नमः हृदयं पूजयामि। त्रिजगद्वन्द्याय नमः स्कन्धौ पूजयामि। जगद्वन्द्याय नमः स्कन्धौ पूजयामि। त्रिजगद्वन्द्याय नमः स्कन्धौ पूजयामि। त्रिजगद्वन्द्याय नमः स्कन्धौ पूजयामि। त्रिजगद्वन्द्याय नमः स्कन्धौ पूजयामि। त्रिजगद्वन्द्याय नमः स्कन्धौ पूजयामि। प्रधान पुरुषाय नमः बाहून् पूजयामि। प्रधान पुरुषाय नमः बाहून् पूजयामि। प्रधान पुरुषाय नमः बाहून् पूजयामि। प्रधानपुरुषाय नमः। बाहून् पूजयामि। प्रधानपुरुषाय नमः बाहून् पूजयामि। प्रधानपुरुषाय नमः बाहून् पूजयामि। अभय वरद हस्ताय नमः हस्तौ पूजयामि। अभय वरद हस्ताय नमः हस्तौ पूजयामि। अभय वरद हस्ताय नमः हस्तौ पूजयामि। अभयवरदहस्ताय नमः हस्तौ पूजयामि। अभयवरदहस्ताय नमः हस्तौ पूजयामि। अभयवरदहस्ताय नमः हस्तौ पूजयामि। नीलग्रीवाय नमः कण्ठं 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 पूजयामि। सद्योजात वामदेव अघोर तत्पुरुष ईशान इति पञ्च वक्त्र पशुपतये नमः मुखं पूजयामि। सद्योजात वामदेव अघोर तत्पुरुष ईशान इति पञ्च वक्त्र पशुपतये नमः मुखं पूजयामि। सद्योजात वामदेव अघोर तत्पुरुष ईशान इति पञ्च वक्त्र पशुपतये नमः मुखं पूजयामि। सद्योजात वामदेवाघोर तत्पुरुष ईशान इति पञ्चवक्त्रपशुपतये नमः मुखं पूजयामि। सद्योजात वामदेवाघोर तत्पुरुष ईशान इति पञ्चवक्त्रपशुपतये नमः मुखं पूजयामि। सद्योजात वामदेवाघोर तत्पुरुष ईशान इति पञ्चवक्त्रपशुपतये नमः मुखं पूजयामि। प्राण जीवनाय नमः नासिकां पूजयामि। प्राण जीवनाय नमः नासिकां पूजयामि। प्राण जीवनाय नमः नासिकां पूजयामि। प्राणजीवनाय नमः नासिकां पूजयामि। प्राणजीवनाय नमः नासिकां पूजयामि। प्राणजीवनाय नमः नासिकां पूजयामि। क्षर अक्षर आत्मिकाय नमः कूर्चं पूजयामि। क्षर अक्षर आत्मिकाय नमः कूर्चं पूजयामि। क्षर अक्षर आत्मिकाय नमः कूर्चं पूजयामि। क्षराक्षरात्मिकाय नमः कूर्चं पूजयामि। क्षराक्षरात्मिकाय नमः कूर्चं पूजयामि। क्षराक्षरात्मिकाय नमः कूर्चं पूजयामि। ताप त्रय अग्नि सन्तप्त समाह्लादन पूर्ण चन्द्र वदनाय नमः मन्दस्मितं पूजयामि। तापः त्रय अग्नि सन्तप्त समाह्लादन पूर्ण चन्द्र वदनाय नमः मन्दस्मितं पूजयामि। ताप त्रय अग्नि सन्तप्त समाह्लादन पूर्ण चन्द्र वदनाय नमः मन्दस्मितं पूजयामि। तापत्रयाग्निसन्तप्त समाह्लादनपूर्णचन्द्रवदनाय नमः मन्दस्मितं पूजयामि। तापत्रयाग्निसन्तप्त समाह्लादनपूर्णचन्द्रवदनाय नमः। स्मितं पूजयामि। तापत्रयाग्निसन्तप्त समाह्लादनपूर्णचन्द्रवदनाय नमः। मन्दस्मितं पूजयामि। भुजङ्ग विलसत् कर्णाय नमः। कर्णौ पूजयामि। भुजङ्ग विलसत् कर्णाय नमः। कर्णौ पूजयामि। भुजङ्ग विलसत् कर्णाय नमः। कर्णौ पूजयामि। भुजङ्गविलसत्कर्णाय नमः। कर्णौ पूजयामि। भुजङ्गविलसत्कर्णाय नमः। कर्णौ पूजयामि। भुजङ्गविलसत्कर्णाय नमः। कर्णौ पूजयामि। दृश्य दर्शन वर्जिताय नमः। नेत्रे पूजयामि। दृश्य दर्शन वर्जिताय नमः। नेत्रे पूजयामि। दृश्य दर्शन वर्जिताय नमः। नेत्रे पूजयामि। दृश्यदर्शनवर्जिताय नमः। नेत्रे पूजयामि। दृश्यदर्शनवर्जिताय नमः। नेत्रे पूजयामि। दृश्यदर्शनवर्जिताय नमः। नेत्रे पूजयामि। नित्य तृप्त आत्मने नमः। फालं पूजयामि। नित्य तृप्त आत्मने नमः। फालं पूजयामि। नित्य तृप्त आत्मने नमः। फालं पूजयामि। नित्यतृप्तात्मने नमः। फालं पूजयामि। नित्यतृप्तात्मने नमः। फालं पूजयामि। नित्यतृप्तात्मने नमः। फालं पूजयामि। शरत् चन्द्र कर उल्लसित शेखराय नमः। शिरः पूजयामि। शरत् चन्द्र कर उल्लसित शेखराय नमः। शिरः पूजयामि। शरत् चन्द्र कर उल्लसित शेखराय नमः। शिरः पूजयामि। शरश्चन्द्रकरोल्लसितशेखराय नमः। शिरः पूजयामि। शरश्चन्द्रकरोल्लसितशेखराय नमः। शिरः पूजयामि। शरश्चन्द्रकरोल्लसितशेखराय नमः। शिरः पूजयामि। साकिनी अम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। साकिने अम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। साकिने अम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। साकिन्यम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। साकिन्यम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। साकिन्यम्बा स्वरूपिणे नमः। मूलाधारं पूजयामि। काकिनी रूप धारिणे नमः। स्वाधिष्ठानं पूजयामि। काकिनी रूप धारिणे नमः। स्वाधिष्ठानं पूजयामि। काकिनी रूप धारिणे नमः। स्वाधिष्ठानं पूजयामि। काकिनी रूपधारिणे नमः। स्वाधिष्ठानं पूजयामि। काकिनी रूपधारिणे नमः। स्वाधिष्ठानं पूजयामि। काकिनी रूपधारिणे नमः। स्वाधिष्ठानं पूजयामि। लाकिनी अम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। लाकिनी अम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। लाकिनी अम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। लाकिन्यम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। लाकिन्यम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। लाकिन्यम्बा स्वरूपिणे नमः। मणिपूरकं पूजयामि। राकिनी अम्बा स्वरूपिणे नमः। अनाहत चक्रं पूजयामि। राकिनी अम्बा स्वरूपिणे नमः। अनाहत चक्रं पूजयामि। राकिनी अम्बा स्वरूपिणे नमः। अनाहत चक्रं पूजयामि। राकिन्यम्बा स्वरूपिणे नमः। अनाहतचक्रं पूजयामि। राकिन्यम्बा स्वरूपिणे नमः। अनाहतचक्रं पूजयामि। राकिन्यम्बा स्वरूपिणे नमः। अनाहतचक्रं पूजयामि। डाकिनी ईश्वरी स्वरूपिणे नमः। विशुद्धिचक्रं पूजयामि। डाकिनी ईश्वरी स्वरूपिणे नमः। विशुद्धि चक्रं पूजयामि। डाकिनी ईश्वरी स्वरूपिणे नमः। विशुद्धि चक्रं पूजयामि। डाकिनीश्वरी स्वरूपिणे नमः। विशुद्धिचक्रं पूजयामि। डाकिनीश्वरी स्वरूपिणे नमः। विशुद्धिचक्रं पूजयामि। डाकिनीश्वरी स्वरूपिणे नमः। विशुद्धिचक्रं पूजयामि। हाकिनी रूपधारिणे नमः। आज्ञा चक्रं पूजयामि। हाकिनी रूप धारिणे नमः। आज्ञा चक्रं पूजयामि। हाकिनी रूप धारिणे नमः। आज्ञा चक्रं पूजयामि। हाकिनी रूपधारिणे नमः। आज्ञाचक्रं पूजयामि। हाकिनी रूपधारिणे नमः। आज्ञाचक्रं पूजयामि। हाकिनी रूपधारिणे नमः। आज्ञाचक्रं पूजयामि। याकिनी अम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। याकिनी अम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। याकिनी अम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। याकिन्यम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। याकिन्यम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। याकिन्यम्बा स्वरूपिणे नमः। सहस्रदलं पूजयामि। श्री चन्द्रशेखर इन्द्र सरस्वती सद्गुरुभ्यो नमः। नमः। सर्वाणि अङ्गानि पूजयामि। श्री चन्द्रशेखर इन्द्र सरस्वती सद्गुरुभ्यो नमः। नमः। सर्वाणि अङ्गानि पूजयामि। श्री चन्द्रशेखर इन्द्र सरस्वती सद्गुरुभ्यो नमः। नमः। सर्वाणि अङ्गानि पूजयामि। श्री चन्द्रशेखरेन्द्र सरस्वती सद्गुरुभ्यो नमो नमः। सर्वाण्यङ्गानि पूजयामि। श्री चन्द्रशेखरेन्द्र सरस्वती सद्गुरुभ्यो नमो नमः। सर्वाण्यङ्गानि पूजयामि। श्री चन्द्रशेखरेन्द्र सरस्वती सद्गुरुभ्यो नमो नमः। सर्वाण्यङ्गानि पूजयामि।